प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्गा चेत्या वनस्पति क्षमया दर्धस्योजसा विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेष प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शेषरे पृथ्व्यां सर्वमानवाः दुर्गा चेत्या वनस्पति क्षमया दर्धस्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेष प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां वनस्पति क्षमया दर्धस्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्षयः एतदेष प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्गा चेत्या वनस्पति क्षमया दर्धस्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेष प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्गा चेत्या वनस्पति क्षमया दर्धस्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसेना समगस्महि पयस्वानग्नादहि तमांसा सृजवर्चसा अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसे
अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता हे
अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या हे अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या ध्यावत् पृथिवी भवतं ये श्रोणे ध्यावत् पृथिवी भवतं ये श्रोणे तेनो मुञ्चतमां वासाः नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे हवींषि सूरीश्वरा हवींषि सूरीश्वरा भूमिमङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 भूमिमङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम्